दशकं 21 भगवत् उपासना प्रकारः। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिर्समुपास्यमानं सङ्कर्षणात्मकमदीश्वर संश्रये त्वाम्। भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवो विऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवल कृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचिललितात्मनि केतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्या प्रियाय धृतकामतनुं भजे त्वाम्। रम्ये यदूचि खलु रम्यकनाम्नि वर्षे तद्वर्षणातमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाह्वयमुक्तराहम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन्। किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टुतनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसख परिपाहि भूमन्। प्लाक्षेकरूपमयिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेऽम्बुरूपमदवायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाग्निलोकाः। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वविकल्प्यमानैः त्वं शिंशुमार वपुषा महतामुपास्य सन्ध्यासुरुन्दिनरकं मम सिन्धुशायिन्। पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 22 अजामिल मोक्षः। अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपतान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलं। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् धिया पुरामनाक् त्वत्स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजा पीतपटा मनोहरा।
अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी नवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृति किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा भवाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयि इति प्रभो त्वत्पुरुषा भवाशिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहीन्नाम भयाकुलो हरेर्इति प्रभो त्वत्पुरुषा भवाशिरे नृणामवद्यापि मुकुन्दकीर्तनं दहत्यगौगान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा भवाशिरे इतीरितैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन्नमस्ते। दशकं 23 दक्ष चित्रकेतुश्चरितम् प्राचेतसस्तु भगवन् परो हि दक्षः त्वत्सेवनं यदित सर्गविवृत्तिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तवृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजत कौलौघान् दौहित्रिसूनुरत तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापायिदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तं नारदस्य सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा ददर्चन विदौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननुते तपस्यन् विद्याधरादिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमति अन्वभजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्षा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चरितो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोददाथ त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलपाय भवत्प्रणुन्नो नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारीं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधिः भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदं ते
त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दृष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्तव ममां पवनालयेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशकं 24 प्रह्लादचरित्रम्। हिरण्याक्षे पौत्री प्रवरवपुषा देव भवता हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भ कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वदार्थम् अधुरिपो विदातारं घोरं सकलु तपसि त्वान चरितः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा धृप्तो जगदिहमभवन्नायकमिदं परिक्षुन्दन्निन्द्राद् अहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्तदितहृदये सूक्ष्मवपुषा नदन्युच्चैतत्रापि अखिल भुवनान्ते च मृगयन् भियायातं नत्वा सकलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरमुमुं गुरुप्रोक्तं चासौ इदमिदं भद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्तैव ववृदे अदीतेषु श्रेष्ठं किमिति परिपृष्टे तदनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् बदोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैरावेत्तः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टो गणशनगराहार विदुतः गिरीन्द्रावक्षिप्तो अहह परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत् ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोषा सान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वत्स्तुतिपरं वृषान्दप्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठ तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् हरे क्वासौ सकल जगदात्मा हरिरिति प्रविन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। दशकं 25 नरसिंहावतारः।
स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आगूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्बोज भूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महा संरम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्यद्भ्रान्तचित्ते सुरे विस्फुर्जद्वललोग्रग्रोमविकसद्वर्ष्म समाजृम्भथाः तप्तस्वर्णसवर्णगूर्णदतिरूक्षाक्षं सठाकेसर प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयातवेदं वपुः व्याप्तव्याप्तमहादरीसकमुखं खड्गोग्रबल्गन्महा जिह्वा निर्गमदृश्यमानसुमहा दंष्ट्रायुकोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुं हृस्त्वस्तवीयस्तर ग्रीवं पीवरदेशतोद्भथनख क्रूरां क्षुदूरोल्बणम् व्योमोल्लङ्घिगणागणोपमगन प्रद्वाननिर्धावित स्पर्द्वालुप्रकरं नमामि भवतः तं नारसिंहं वपुः नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गधाभीषणं दैत्येन्द्रं समुपाद्रवन्तमधृता दोर्व्यां पृथिव्याममुं वीरो निर्गलितोतकट्कपलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवन ग्रासोद्यतं त्वामहो भ्राम्यं तं दितिजादमं पुनरपि प्रोद्गृह्य दोर्व्यां जवात् द्वारे तोरुयुगे निपात्य नखरान् व्युत्काय वक्षो भुवि निर्बिन्दन्नदिगर्भनिर्भरगलत् द्रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशुरक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाकाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुदिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्थां ददौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये समभिद्वकोपमुषितं दुर्वारगुर्वारवम् अप्येतुं न शशाक कोऽपि भुवने दूरे स्थिताभीकः सर्वे शर्वविरिञ्चि वासवमुखा प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषदाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयो न मध्यपभये तारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समदाः स्तोत्रैरतोद्गायतः तस्या कामधियोऽपि ते नितवरं लोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टित विभो श्रीतापनीयाभिध श्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते तत्तादृड्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम् प्रह्लादप्रियहे मरुत्पुरपते सर्वामयात् पाहि माम्
आनन्दचिन्मयने शरणं गुरुवायूरप्पने शरणं श्रीचोटानिक्करम्मने शरणं गोपिकाजीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते।